नीतिवचनानि। निन्दन्तु नीतिनिपुणाः यदि वास्तुवन्तु लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम्। अद्यैव वा मरणमस्तु युगान्तरे वा न्यायात्पथः प्रविचलन्ति पदं न धीराः। वरमेको गुणी पुत्रो न च मूर्खः सतान्यपि एकश्चन्द्रस्तमो हन्ति न च तारागणो अपि च। आचारः कुलमाख्याति देशमाख्याति भाषणम् सम्भ्रमः स्नेहमाख्याति वपुराख्याति भोजनम्। यस्मिन् देशे न सम्मानो न वृत्तिर्न च बान्धवाः न च विद्यागमोऽप्य अस्ति वासस्तत्र न कारयेत्। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मादेव वक्तव्यं वचने का दरिद्रता।